वेदिकायाम् उपविष्टवतां ज्येष्ठानां तथा मम पुरतः उपविष्टवतां सर्वेषां कार्यकर्तॄणां पुरतः सविनयं प्रणम्य संस्कृतक्षेत्रे अस्माभिः किं करणीयम् इति किञ्चित् भवद्भिः सह समालोचयितुम् इच्छामि। तदेव वयम् अद्य आरभ्य कुर्मः चेत् अस्माकं जीवने अपि आनेतुं शक्नुमः। सर्वत्रापि वयं द्रष्टुं शक्नुमः तस्य पृष्ठतः एकः प्रयत्नः भवति। तस्य संस्कृते अनामिकतया कार्यकरणम् इति वदति। कार्यं कुर्मः किन्तु तत्र नाम पद अथवा अधिकारः तादृशप्रतीक्षा एव वयं स्वस्य स्वस्य स्थाने संस्कृतदीपस्य प्रज्वालनं कुर्मः। यदा वयम् इतः संस्कृतदीपं स्वीकृत्य गच्छामः कदापि तस्य दीपस्य निर्वापणं न भवेत्। तदर्थं प्रतिदिनं कार्यमस्ति पठनं। मुख्यतया वयम् अध्ययनम् अध्यापनं इति स्वीकृतवन्तः। तस्य कार्यस्य सार्थकतां प्राप्तुं प्रतिदिनमपि पञ्चपदानि वयं जानीमः चेत् तानि पञ्चपदानि न आगच्छन्ति। वयं तत्र वक्तुं शक्नुमः। छात्रः उपस्थापनम् अनन्तरम् अभ्यासः। संस्कृतं भवेत्। वयं सामान्यप्रश्नं पृच्छामः। प्रथमतया भवतः नाम किम् इति पृच्छामः। प्रथमप्रश्ने एव तस्य मुखतः उत्तरं न आगच्छति चेत् स्फुटं कष्टमस्ति। संस्कृतेन सम्भाषणं न शक्नोति इति एकः विचारः आगच्छति। तस्मात् शिक्षकस्य मनसि धैर्यम् आवश्यकम्। अहं पृच्छामि चेत् सः उत्तरं वदति एव। तदर्थं किं करणीयम्? तदर्थं वयं सोपानानि उपयुज्य पाठयामः। अध्यापकस्य कार्यं संस्कृते पाठयति इति एकं क्रियापदमस्ति किल? पठति पाठयति। निजन्तमस्ति पाठयति इति। निजन्तस्य कः अर्थः? पठितुं प्रेरयति इत्येव अर्थः। पठितुं प्रेरयति तदेव अध्यापकः करोति। स्वयं पठनं तेनैव करणीयमस्ति। किन्तु शिक्षकस्य कार्यं किं? पठितुं सः प्रेरणां ददाति। तत् कार्यं वयं कुर्मः चेत् द्रष्टुं शक्नुमः। एकैकः भिन्नभिन्नराज्यतः आगच्छति। भारतस्य वैशिष्ट्यमपि तदेव। तत्रत्य वेशभूषादिकं भिन्नं भवेत्, भोजनस्य रीतिः भिन्नं भवेत्। तदापि अस्माकं सर्वेषां योजनां करोति किमस्ति तद्? संस्कृति। तदेव भारतस्य सम्पूर्णम् एका माला अस्ति चेत् मालायां भिन्नभिन्नपुष्पाणि भवन्ति। समानपुष्पेण मालानिर्माणं न भवति किल? विविधपुष्पैः मालानिर्माणं भवति। किन्तु तस्य अन्तरङ्गे एका तन्तु भवति। सर्वेषां योजनं करोति सा तन्तु उपयुज्य। तन्तुः बहिः दृश्यते वा? न, बहिः द्रष्टुं न शक्यते। किन्तु सर्वान् योजयित्वा अन्तरङ्गे ऐकमत्येन सर्वान् संस्थाप्य तद् तिष्ठति। तादृशरीत्या संस्कृतं भारते भिन्न
भिन्नभिन्नराज्ये केरलेषु मलयाळभाषा अस्ति, तमिळ्नाडु गच्छति तमिळ्भाषा अस्ति, कर्णाटकं कन्नडभाषा अस्ति, एवं भिन्नभिन्नं हिन्दी भाषा अस्ति, व्रजभाषा अस्ति, अवधभाषा अस्ति, भिन्नभिन्नप्रदेशे भिन्नभिन्नभाषाः सन्ति। किन्तु सर्वत्रापि किमस्ति? संस्कृतमस्ति। मलयाळभाषां भवन्तः पश्यन्ति चेत् 80% पदानि संस्कृतपदानि सन्ति। सर्वासु भाषासु तस्य अन्तरङ्गे संस्कृतम् इति अस्ति इति कारणेन एव वयं सर्वे अपि तां भाषाम् अतिशीघ्रं वयम् अवगन्तुं शक्नुमः। अनन्तरं वयं कुत्र कुत्र गच्छामः, कुत्रापि भवतु, भारते वा भवतु भारतात् बहिः वा भवतु, अस्माकं स्वभावः कः भवेत्? अस्मान् परितः एकं पुष्पं विकसति चेत् किं भवति? पुष्पस्य विकासः भवति चेत् किं भवति? तत्र सुगन्धस्य प्रसारः भवति किल? स्वाभाविकम् अस्ति तत्। पुष्पस्य विकासे सुगन्धस्य प्रसारः कथं भवति, तादृशरीत्या एव वयं यत्र कुत्रापि गच्छामः अस्माकं हृदयकमलस्य विकासः यदा भवति तेन द्वारा किं भवेत्? तत्र सर्वत्र भारतीयसंस्कृतेः सुगन्धस्य प्रसारः भवेत्। कर्णाटके पेजावर मठाधिपति स्वामीजी अस्ति, तेन एकवारम् एकवाक्यम् उक्तम्, आकाशे बहूनि नक्षत्राणि सन्ति किन्तु विकासः भवति, भारतीयसंस्कृतेः विकासः भवति। यदा यदा विकासः भवति सम्पूर्णं विश्वमपि वयं तत्र आनेतुं शक्नुमः। विकासः एव अस्माकं प्रक्रिया भवेत्, सङ्कोचप्रक्रिया न भवेत् कदापि। अन्यस्य कस्यापि स्थानं नास्ति इति न चिन्तनीयम्। मम यत् हस्ते यदस्ति तदेव लोके उत्तममस्ति, अन्यत् सर्वमपि असमीचीनमस्ति इत्यादि चिन्तनं कदापि अस्माकं मनसि न भवेत्। अत्र अपि आरम्भसमये वयं मन्त्रान् उक्तवन्तः। मन्त्रे किमस्ति? भद्रं कर्णेभिः शृणुयाम देवाः। भवन्तः चिन्तितवन्तः तस्य अर्थः कः? मम कर्णद्वारा भद्रमेव मया श्रोतव्यं। भद्रम् इत्युक्ते कः अर्थः? उत्तमं, मङ्गलं, शुभम् एव मया श्रोतव्यं। मया उत्तममेव श्रोतव्यम् इत्युक्ते केवलं मम उत्तमं भवति चेत् न पर्याप्तं किल? मां परितः यत्र अहमस्मि तत्र सर्वत्र उत्तमानि कार्याणि चलन्ति चेदेव, भद्रं भवति चेदेव मया भद्रं शक्यते। मम उत्तमं भवतु इति प्रार्थना न, मम सुखं भवतु इति प्रार्थना न। मां परितः सर्वत्रापि यत्र यत्र मम सान्निध्यं भवति तत्र सर्वत्रापि सर्वेषामपि सौख्यं भवतु, आनन्दः भवतु, सन्तोषः भवतु इत्येव अस्माकं प्रार्थना भवेत्। तादृशरीत्या वयं कुत्र भवामः, संवादशालायां वा भवतु, गृहे वा भवतु, ग्रामे वा भवतु, नगरे वा भवतु, विदेशे वा भवतु, यत्र कुत्रापि भवन्तः गच्छन्तु, किन्तु यदा अहं तत्र भवामि मां परितः वदति आकर्षयति इति कृष्णः। सर्वेषाम् आकर्षणं करोति सः। कस्य कस्य आकर्षणं कृतवान् भगवान् कृष्णः? न केवलं धनिकानां, न केवलं बुद्धिमतां, सर्वेषामपि, गोपालकानां, गोपिकानां किल, ग्रामीणजनानाम्, अत्यन्तं सामान्यजनानां सर्वेषामपि आकर्षणं तेन कृतम् इति कारणेनैव सः कृष्णः इति जातः। एकैकदेवस्यापि
नाम भवन्तः स्वीकृत्य पश्यन्तु। विष्णुः इति अस्ति, कः अर्थः? संस्कृतस्य अध्ययनं तदर्थमपि भवेत्, व्याप्नोति इति विष्णु, सर्वत्रापि व्याप्तिः भवति तत्। सहस्रनाम आरम्भ एव कथमस्ति? विश्वं विष्णुर्वषट्कारो, समग्र विश्वे अपि तस्य व्याप्तिः भवेत्। तादृशं समग्र विश्वमपि वयं सर्वत्रापि अस्माकं प्रयत्नेन, अस्माकं समर्पणेन, अस्माकं जीवनेन वयं संस्कृतस्य प्रसारणं कुर्मः। तदर्थमेव अत्रत्य शिक्षणं भवतु, तदर्थमेव अत्र आगत्य भवन्तः 15 दिनानि भवन्तः साधनां कृतवन्तः। तां साधनां तदर्थमेव भवतु इति भगवत्याः वाग्देव्याः सरस्वत्याः पुरतः गोपिकानां किल ग्रामीणजनानाम् अत्यन्तं सामान्यजनानां सर्वेषामपि आकर्षणं तेन कृतम् इति कारणेनैव सः कृष्णः इति जातः। एकैकदेवस्यापि नाम भवन्तः स्वीकृत्य पश्यन्तु। विष्णुः इति अस्ति, कः अर्थः? संस्कृतस्य अध्ययनं तदर्थमपि भवेत्, व्याप्नोति इति विष्णु, सर्वत्रापि व्याप्तिः भवति तत्। सहस्रनाम आरम्भ एव कथमस्ति? विश्वं विष्णुर्वषट्कारो, समग्र विश्वे अपि तस्य व्याप्तिः भवेत्। तादृशं समग्र विश्वमपि वयं सर्वत्रापि अस्माकं प्रयत्नेन, अस्माकं समर्पणेन, अस्माकं जीवनेन वयं संस्कृतस्य प्रसारणं कुर्मः। तदर्थमेव अत्रत्य शिक्षणं भवतु, तदर्थमेव अत्र आगत्य भवन्तः 15 दिनानि भवन्तः साधनां कृतवन्तः। तां साधनां तदर्थमेव भवतु इति भगवत्याः वाग्देव्याः सरस्वत्याः पुरतः नाम इति। किन्तु भवन्तः चिन्तयन्तु, तस्य पृष्ठतः 11 सोपानानि सन्ति। एकैक पाठ्यबिन्दुः अपि तादृशरीत्या प्रथमं शिक्षकः 3 वारं वदति। एतत् सर्वम् अत्र पाठितं किल? मम नाम पद्मकुमारः इति वदति। कथं वदति सः? एवं वदति। किं किं करोति तत्र? साभिनयम्, अभिनय सहितं सः स्वनाम 3 वारं वदति। अनन्तरं किं करोति? अनन्तरं प्रश्नं पृच्छति किल? प्रथमं किं करोति? उत्तरं वदति। उत्तरम् उक्त्वा प्रश्नं पृच्छति। तदा तस्य मनसि अपि भवति, मया वक्तुं शक्यते इति एकं धैर्यं तस्य यदा भवति, तस्मिन् सन्दर्भे एव वयं प्रश्नं पृच्छामः। प्रथमम् उत्तरं तस्य अन्तरङ्गे वयं स्थापयामः, तदनन्तरमेव वयं प्रश्नं पृच्छामः। सः जानाति एव इति अध्यापकस्य मनसि, शिक्षकस्य मनसि तादृशधैर्यमस्ति चेदेव सः प्रश्नं पृच्छति। एतादृश मानसिकस्थितिः समाजे यदा कार्यं कुर्मः तदापि अस्माकम् अन्तरङ्गे आवश्यकम्। वयं कथं चिन्तयामः? अहं वदामि चेत् सः अर्थम् अवगच्छति एव इति चिन्तनीयम्। अहं संस्कृतेन सम्भाषणं करोमि, अन्ये न अवगच्छन्ति इति भवान् चिन्तयति चेत् अन्ये न अवगच्छन्ति। अन्यैः अवगन्तव्यं चेत् अस्माकं सम्भाषणे किं किम् आवश्यकं? प्रथमतया पदं पदं वक्तव्यं किल? मिलित्वा धन्यवादः।